श्रीगुरुभ्यो नमः। हरि ओम। मुखौ सुंदरतरौ सुनातौ सुखचित्तनो सुराराधितपादाब्जो रमानारायणो तुमः लसतु श्रीमदानन्दतीर्थेन्दुर्नो हृदम्बरे यद्वचश्चन्द्रिका स्वान्तसन्तापं विनिकृन्तति तपस्वाध्याय शुश्रूषा कृष्णपूजा रतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः। हरि ओम। षड्वर्षात् पूर्वं परमपूज्यानां श्री श्री विश्वेशतीर्थ श्रीपादानाम् अनुग्रहेण अस्माकं श्री विश्वेशतीर्थ गुरुकुलं प्रारम्भकाले तु तस्य नाम नासीत्। अनामधेयरूपेणेव पाठस्य प्रारम्भः अभवत्। परन्तु गच्छता कालेन यथा सरलकठिनसंस्कृतमाध्यमेन सर्वेपि संस्कृतमधीत्य तथैव शास्त्रग्रन्थानामपि अध्ययनं कर्तुम् आरब्धवन्तः। समग्रस्य मध्वविजयस्य अध्ययनं कर्तुम् आरब्धवन्तः। संग्रहरामायणस्य, संक्षेपरामायणस्य, भागवतसारोद्धारग्रन्थस्य अध्ययनं कर्तुं यदा शिष्याः प्रारब्धवन्तः तदा काचन अनुवादसभा कारणीया इति मनसि आगता। तद् मनसि निधाय तदा किमपि एकं अस्माकं नामधेयम् आवश्यकं खलु। तदा अस्माकं गुरुचरणानामेव अनुग्रहेण इदं प्रारब्धम्। अतः अस्याः विश्वेशतीर्थगुरुकुलम् इति नाम तदा मनसि आगतः। तदर्थम् इदानीं विश्वेशतीर्थगुरुकुलम् इति संस्थायाः अथवा गुरुकुलस्य आन्लैन् गुरुकुलस्य माध्यमेन एषा सभा आयोजिता वर्तते। सभायाः नाम अपि विश्वज्ञ मोदिनी सभा इति। विश्वज्ञः परमात्मा। अनुवादं कुर्मः तथैव शास्त्राध्ययनं कुर्मः चेत् परमात्मनः आनन्दः भवति इति तु निश्चयः। अतः परमात्मनः आनन्ददायिनी सभा एषा। तथैव विश्वज्ञः नाम मध्वाचार्यः अपि। विश्वज्ञः इति मध्वविजये मध्वाचार्यस्य नाम। तस्य ग्रन्थस्य एव अध्ययनं कुर्मः। तत्त्वनिर्णयस्य वा श्रीमध्वविजयस्य वा रामायणस्य वा तस्यैव ग्रन्थस्य अध्ययनं कुर्मः इति कृत्वा तस्य मोदिनी भवति एषा सभा। अतः विश्वज्ञमोदिनी सभा। अन्ये च विश्वज्ञाः अस्माकं गुरुचरणाः विश्वेशतीर्थश्रीपादाः ते च प्रतिदिनं स्वाध्यायप्रवचनान् प्रबोधितव्यम् इति उक्तानुसारेण एकमपि दिनं विना अध्यापनं न यापितवन्तः। काचन उक्ति अस्ति, तद्दिनं दुर्दिनं मन्ये मेघच्छन्नं तु दुर्दिनम् इति। इदानीं मेघच्छन्नं वर्तते, तद्दिनं दुर्दिनम् इति। किमपि कर्तुम् अस्माकम् उत्साहः एव न भवति खलु। तथा एका लोकोक्ति अस्ति, तद्दिनं दुर्दिनं मन्ये मेघच्छन्नं तु दुर्दिनम्। परन्तु विद्यामान्य श्रीमन्शरणाः तथा विश्वेशतीर्थश्रवणाः वदन्ति स्म मेघच्छन्नं तु दुर्दिनम् इति न, यस्मिन् दिने श्रीमदाचार्यग्रन्थानाम् अध्ययनं न भवति तद्दिनं दुर्दिनम्। अतः मेघच्छन्नं तु भवत्येव, मासचतुष्टयमपि मेघच्छन्नं भवति। तत्र तस्य दुर्दिनं तु नास्ति। यस्मिन् दिने आचार्यग्रन्थानाम् अध्ययनं न भवति तद्दिनं दुर्दिनम् इति विद्यामान्यतीर्थश्रीपादाः विश्वेशतीर्थश्रीपादाः वदन्ति स्म। अतः तेषाम् आदेशानुसारेण तेषाम् अनुग्रहेणेव एषा सभापि प्रारब्धा वर्तते। यतोहि अनेके जानन्ति, केचन तत्र यदा वयं तृतीय आवृत्तेः समाप्तिं कृतवन्तः तदा श्रीपादानां समीपे गतवन्तः। तदा ते एकं सर्टिफिकेट् अपि दत्तवन्तः। बहु आनन्देन सर्वेपि भवन्तः समीचीनतया अध्ययनं कुर्वन्ति इति आशीर्वादमपि दत्तवन्तः तदा। अतः तृतीया सभा एषा आयोज्यमाना, एषा तृतीया सभा। तत्त्वसङ्ख्यानतत्त्वविवेकग्रन्थमङ्गलानन्तरम् एका सभा तत्र आयोजिता आसीत्।
तदनन्तरं रविमहोदयस्य गृहे प्रभञ्जनमहोदयस्य गृहे इदानीम् अस्मिन् वर्षे अस्माकं नारायणराव महोदयस्य तथा शोभा दम्पत्योः गृहे एषा सभा आयोजिता वर्तते। अस्यां सभायाम् अध्यक्षस्थानं वहन्ति अस्माकम् आचार्यः भीमसेन उत्तराचार्यः। एते च आचार्याः मित्रवर्याः एव, परन्तु एते विद्वत्सु मन्मित्रवर्याः नास्ति, मज्येष्ठाः एव। यतोहि एते च आचार्याः परमपूज्य श्रीपादानां सन्निधाने वर्षद्वयं यावत् श्रीमन्न्यायसुधाम् अधीत्य तदा परीक्षामपि तत् प्रदाय समग्रां न्यायसुधा परीक्षां दत्तवन्तः। इदानीं तु अनेके जनाः तथा कुर्वन्ति, परन्तु तस्मिन् काले केपि एतादृशं साहसं न कुर्वन्ति स्म। समग्रन्यायसुधां परीक्षां ददामि इति तदा केपि तथा साहसं न कुर्वन्ति। तस्मिन् काले वर्षद्वयं यावत् बहु अहरः सञ्जापयितवत् अहरः अध्ययनमेव कृत्वा प्रतिदिनम् अध्ययनं कृत्वा समग्रां श्रीमन्न्यायसुधां परीक्षां प्रदाय परमपूज्यानां विश्वेशतीर्थश्रीपादानां तथैव विश्वप्रसन्नतीर्थश्रीपादानाम् अनुग्रहभाजः अभवन्। तथैव अथ च अध्ययनानन्तरम् अध्यापनमपि कर्तव्यम्, अधीतस्य विषयस्य अध्यापनं कर्तव्यम्। अतः तदनन्तरं ये सुधापरीक्षां तत्र प्रदास्यन्ति तेषां निर्माणे, तादृशानां छात्राणां निर्माणे एव एते इदानीं रताः वर्तन्ते। अनेके छात्राः आचार्याणां सकाशे श्रीमन्न्यायसुधाग्रन्थस्य परीक्षार्थं सिद्धतां कृत्वा इदानीं परीक्षां प्रदास्यन्ति। तादृशाः आचार्याः सुहृदः विद्वत्तल्लजाः भीमसेन उत्तराचार्याः अध्यक्षस्थानं स्वीकृतवन्तः, अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र समागतवन्तः इति तेषां हार्दं स्वागतं जातः। तथैव अस्मिन् दिने यतोहि दुर्दिनत्वं वर्तते, तथापि सर्वेपि बहु शीघ्रमेव समागताः छात्राः सर्वेपि अद्य अनुवादं कुर्वन्ति। भवद्भ्यः अपि अस्माकं नारायणराव शोभा दम्पत्योः पक्षतः तथैव अस्माकं गुरुपक्षतः मत्पक्षतश्च स्वागतं व्याहरामि। इदानीम् अनुवादसभा प्रचलति। आदौ तत्त्वनिर्णयस्य छात्राः तथैव अन्ये छात्राः अनुवादं कुर्वन्ति। अनुवादस्य प्रारम्भः भवति।